सर्वेभ्यो नमो नमः। अद्य आवां वैयाकरणसिद्धान्तकौमुद्याः समासे प्रथमम् अव्ययीभावसमासस्योपरि विचारः क्रियते। तत्र सर्वप्रथमं सूत्रं वर्तते समर्थः पदविधि। द्विपदात्मकम् इदं सूत्रं। समर्थः इत्यपि प्रथमान्तं, पदविधि इत्यपि प्रथमान्तं। तत्र परिभाषासूत्रमेतत्। तत्र पदविधि इत्यस्य विग्रहो वर्तते पदस्य विधि पदविधि। अत्र अस्य अर्थः वर्तते पदोद्यस्य विधि। तर्हि सूत्रस्य अर्थः भवति पदोद्यस्य विधौ समर्थः इत्युपतिष्ठति। तर्हि अत्र समर्थ इति पदं वर्तते। तर्हि सामर्थ्यं नाम किमिति चेदुच्यते सामर्थ्यं नाम ययोः पदयोः समासः चिकीर्षितः तयोः पदयोः परस्परान्वयित्वं सामर्थ्यं। तर्हि सामर्थ्यं च द्विधा भवति। विपेक्षा सामर्थ्यम् एकार्थी भावश्च। विपेक्षा सामर्थ्यस्य लक्षणं वर्तते स्वार्थपर्यवसायिनां पदानाम् आकाङ्क्षादिवसाद्यः परस्परान्वयः, सा विपेक्षा। एकार्थी भावस्य च लक्षणं वर्तते पृथक् पृथक् अर्थोपस्थापकानां पदानां समुदायशक्त्या विशिष्टैकार्थोपस्थापकत्वम् एकार्थी भावत्वं। पुनश्च विपेक्षारूप सामर्थ्यं कुत्र भवति इति चेत् इत्याकाङ्क्षायाम् उच्यते। विपेक्षारूप सामर्थ्यं वाक्ये भवति यथा राज्ञः पुरुषः इत्यादौ। एकार्थी भावश्च समासे भवति राजपुरुष इत्यादौ। तर्हि अत्र यदि समासे विपेक्षारूप सामर्थ्यं स्वीक्रियते चेत् तर्हि रिद्धस्य राजपुरुष इति प्रयोगापत्तिः भविष्यति। राजपदार्थान्वयाभिप्रायेण कथं, यतो हि तत्र राज्ञः पुरुषः इति राज्ञः इत्यपि पदार्थं भवति, पुरुषः इत्यपि पदार्थं भवति। तर्हि राज्ञः इत्यस्य राज्ञः इति पदार्थं भवति, तस्य पदार्थेन रिद्धस्य अनेन अन्वयः भवति। तर्हि रिद्धस्य इत्यस्य राजपदार्थान्वयाभिप्रायेण रिद्धस्य राजपुरुष इति प्रयोगापत्तिः वर्तते यदि विपेक्षारूप सामर्थ्यं स्वीक्रियते वृत्तौ। अतएव वृत्तौ समासवृत्तौ एकार्थी भावरूप सामर्थ्यं स्वीक्रियते। एकार्थी भाव सामर्थ्य स्वीकारे अत्र किं भवति, राज्ञः पुरुषः राजपुत्रः, अत्र राजविशिष्टः पुरुषः इति पदार्थः भवति। तर्हि राजपुरुष इति पदार्थं भवति, अथ च राज्ञः पुरुषश्च पदार्थैकदेशः वर्तते। तर्हि अत्र एकः न्यायः प्रवर्तते पदार्थः पदार्थेनान्वेति न तु पदार्थैकदेशेन। तर्हि अत्र रिद्धस्य इति पदार्थः पदार्थेन राजपुरुष इत्यनेनैव तस्य अन्वयो भवति। तत्र राज्ञः इति पदार्थैकदेशः वर्तते, तेन सह रिद्धस्य इत्यस्य अन्वयो न भविष्यति, न भवति। तस्मात् रिद्धस्य राजपदार्थान्वयाभिप्रायेण रिद्धस्य राजपुरुष इति प्रयोगो न भवति। अग्रे वदतु। अग्रे सूत्रं वर्तते प्राक् कडारात् समासः। अस्य वृत्तिः वर्तते कडाराकं धारे ततः प्राक् समासः इत्यपि क्रियते। तर्हि एकं सूत्रं वर्तते कडाराकं धारे। अनेन सूत्रेण प्राक् किं समास इत्यस्य अधिकारः गच्छति। कडाराकर्मधारे सूत्रतः प्राक् समासः इत्यपि क्रियते। तस्मात् अत्र समासः इत्यस्य अनुवृत्ति गच्छति अग्रिम सूत्रे सह सुपायति सूत्रे। तर्हि अग्रिम सूत्रं अत्र अन्यापि काचित् वर्तते भो। प्राक् आकदारात् इत्येव सूत्रे प्राग्रहणं किमर्थं न आगच्छति, अहं वदामि। तत्र आकदारात् इत्येव सिद्धे अस्य तत्र समासः इत्यस्य अनुवृत्तिः आगच्छति। तर्हि आकदारात् समासः इति क्रियते इति अर्थो भविष्यत्येव। तर्हि तत्र प्राक् कदारात् इत्यत्र प्राग्रहणं किमर्थम् इति चेदुच्यते तत्र प्राक् कदारात् प्राग्रहणेन एक संज्ञाधिकारात् तत्र समासंज्ञाया सह एव तत्र अव्ययीभावादि संज्ञायाः समुच्चयार्थमपि समुच्चयमपि यथा स्यात् तदर्थम् अत्र सूत्रे प्राग्रहणं वर्तते इति। पुनश्च अग्रे सूत्रं वर्तते सः सुपा इति। अत्र सुभामन्त्रिते पराङ्गवत् स्वरे अनेन सूत्रेण सुप् इत्यस्य अनुवृत्तिः आगच्छति।
तर्हि तर्हि अत्र सुबन्तं समर्थेन सुबन्तेन सह समस्यते इति अर्थः भवति। पुनश्च अत्र सः इति यदि अत्र सुबा इति सूत्रकरणेनैव सुबन्तं समर्थेन सुबन्तेन सह समर्थेन सुबन्तेन समस्यते तत्र सहार्थस्य अपि लाभो भविष्यत्येव। तर्हि सूत्रे सः इति इत्यस्य ग्रहणं व्यर्थम् अच्छा व्यर्थं सद् ज्ञापयति अस्य सूत्रस्य योगभागः भवति। तर्हि तत्र सः इति प्रथमो योगः भवति, सुपा इति द्वितीयो योगो भवति। तर्हि तत्र प्रथमयोगस्य साहित्यस्मिन् प्रथमयोगे सुबामन्त्रिते पराङ्गवत् स्वरे अनेन अनेन सुप् इति आगच्छति। तर्हि अथ च समर्थः पदविधि अनेन समर्थ इति पदम् आगच्छत्येव तस्य तृतीयान्ततया विपरिणामः क्रियते। तर्हि अर्थो भवति सुबन्तं समर्थेन सह समस्यते। अत्र सूत्रस्य यः योगभागः कृतं वर्तते तत् इष्टसिद्ध्यर्थं वर्तते। अतएव स कतिपय तेन किं भवति अत्र सुबन्तं समर्थेन सह समस्यते इत्युक्ते समर्थः सुबन्तः भवतु वा तिङन्तः भवतु वा उभयावस्थायामेव समासो भविष्यति। तर्हि किन्तु सर्वत्र तिङन्तस्थले न भवति। अतएव वृत्तौ एव दीक्षिन् महोदय उक्तं यो विभागस्य इष्टसिद्ध्यर्थत्वात् कतिपय तिङन्तोत्तरपदो अयं समासः। अर्थात् कतिपय एव तिङन्तोत्तरपदे अयं समासः भवति। सर्वत्र तिङन्त उत्तरपदे समासो न भवति। यथा राम गच्छति श्याम गच्छति इत्यादि सर्वत्र न भवति। तो कतिपय तिङन्तोत्तरस्थले एव भवति। यथा पर्यभूषयत्, अत्र पर्यभूषयत् इत्यत्र परि इत्यस्य अभूषयत् इति तिङन्तेन सह समासः भवति। अनुव्यचलत् इत्यत्र प्रथमं वि इत्यस्य अचलत् इत्यनेन साकं समासो भवति। पुनश्च अनु इत्यस्य व्यचलत् अनेन समासो भवति। ते अत्र सुबन्तं वर्तते, अनु इति सुबन्तं समर्थः वर्तते, अनु व्यचलत् इति। अतः सुबन्तं समर्थेन सह समस्यते, अतः समासो भवति। समासे कृते अनु व्यचलत् इति प्रयोगस्य सिद्धिः भवति। अथ च अत्र प्रथमयोगः साहित्यस्य व्याख्यानं जातम्। अग्रे सुपा इति द्वितीयो योगः, तत्रापि सुपामन्त्रिते पराङ्गवत्सरे अनेन सुप् इति प्रथमान्तस्य निवृत्तिः आगच्छति। अथ तर्हि अथ च समर्थपदम् आगच्छत्येव। तर्हि अर्थो भवति सुबन्तं समर्थेन सुबन्तेन सह वा समस्यते। तर्हि अस्य उदाहरणं वर्तते पूर्वं भूतो भूतपूर्वः। अत्र पूर्व अं भूत्सु इति अलौकिकविग्रहे सुबन्तं पूर्व अं समर्थ सुप् भूत्सु इत्यत्र सु तत्प्रकृति सुबन्त भूत्सु तेन सह समस्यते। तर्हि तेन सह समस्यते। तर्हि अत्र पूर्वं भूतः इति भवति। पुनश्च अत्र समासत्वात् अत्र कृत् तद्धित् समासाश्च अनेन अस्य प्रातिपदिक संज्ञा भवति। तर्हि अग्रे किं भवति भवान् वदतु। तत्र समासत्वात् प्रातिपदिक संज्ञा भवति। प्रातिपदिकत्वात् तत्र सूत्रं पठते सुपो धातु प्रातिपदिकयोः एतयोः अवयवस्य सुपो लुक् इति वृत्तिः। तत्र सुपो धातु प्रातिपदिकयोः, धातुस्य प्रातिपदिकं चेत् धातु प्रातिपदिकौ तयोः धातु प्रातिपदिकयोः। अत्र तर्हि धातु प्रातिपदिकयोः अवयवस्य सुपः लुक् भवति। तस्मात् अत्र सुबन्तत्वात् प्रातिपदिक संज्ञा भवति। प्रातिपदिकत्वात् तत्र प्रातिपदिकावयव सुप् भविष्यति अत्र एते। तस्मात् तस्य किं भवति लुक् भवति। तेन पूर्व भूत् इति भवति। एवञ्च अत्र तेन अत्र अग्रे सूत्रं प्रवर्तते प्रथमानुदृष्टं समासोपसर्जनम्। यतोहि समासोदायकशास्त्रे अत्र समासोदायकशास्त्रं वर्तते सः सुपा इति। समासोदायकशास्त्रे प्रथमान्तं यत् पदं तत् पूर्वम् इति प्रथमान्तं भूत्। समासोदायकशास्त्रे प्रथमान्तं पदं सः सुबामन्त्रिते पराङ्गवत्सरे इति सूत्रे वर्तमानः सुप् इति। तेन तद्बुद्धिं लक्ष्यस्थं यत् पदं तद्बुद्धिं लक्ष्यस्थम् अत्र पूर्वमिति वर्तते भूत् इति। तस्मात् अत्र उभयोः उपसर्जन संज्ञा भवति। एवञ्च अग्रे सूत्रं वर्तते उपसर्जनं पूर्वम्। अस्य अर्थः वर्तते यस्य उपसर्जन संज्ञा भवति तस्य प्राक् प्रयोगः भवति। समासे उपसर्जनं प्राक् प्रयोज्यमिति। तस्मात् समासे यस्य उपसर्जन संज्ञा भवति तस्य प्राक् प्रयोगः भवति। तर्हि अत्र
पूर्वम् इत्यपि उपसर्जनम् एवं च भूत् इत्यपि उपसर्जनम् तर्हि अत्र कस्य प्राक् प्रयोजनं भवति इति तर्हि अत्र एकं सूत्रं वर्तते भूतपूर्व चेट् इति। अस्मिन् सूत्रे भगवता पाणिनिना भूत शब्दस्य पूर्वनिपातः कृतः, तस्मात् एव ज्ञायते यत् अत्र भूत शब्दस्य पूर्वनिपातः भवति तेन भूतपूर्वः इति भवति। एवं च सु आगच्छति, सु इत्यस्य ऋत्व विसर्गः भवति, तस्मात् अत्र भूत शब्दस्य पूर्वनिपातः भवति, तस्मात् भूतपूर्व इति भवति, तस्मात् भूतपूर्व इति भवति। एवं च अत्र एकदेश स्वीकृतम् अनन्यवत् इति न्यायेन इति परिभाषया अत्र यत् पूर्वं भूत् इत्यत्र प्रातिपदिकत्वम् आसीत् तस्य भूतपूर्व इत्यत्र अतिदेशः क्रियते। तेन भूतपूर्व इत्यपि प्रातिपदिकं भवति, प्रातिपदिकत्वात् सु आगच्छति, तस्य ऋत् विसर्गे कृते सति भूतपूर्वः इति सिद्ध्यति। अग्रे किं सूत्रमिति वदतु। एवं च अत्र एकं वार्तिकम् अपि वर्तते, इवेम समासो विभक्तिलोपश्च। अस्य अर्थार्थे यदा इवेन साकं समासः भवति तर्हि यद् विभक्ति वर्तते तस्य लोपः न भवति, अलोपः, तस्मात् लोपः न भवति। तर्हि जीमूतस्यैव अत्र जीमूत गस् इव इति वर्तते। तर्हि अत्र यत् समासः भवति एवं च गस् इत्यस्य स्य आदेशः भवति जीमूतस्य इति भवति, तस्मात् इदं वार्तिकं प्रवर्तते। तर्हि अत्र सहसुपायतेन प्रथमं समासः भवति एवं च तस्य गस् इति विभक्ति तस्य लोपः न भवति, तस्मात् तस्य स्य आदेशे कृते सति जीमूतस्य इव इति भवति, गुणे कृते सति जीमूतस्य इति सिद्ध्यति। अग्रे किं सूत्रं वदतु। अग्रे सूत्रं वर्तते अव्ययं विभक्ति संयुक्त समृद्धि वृद्ध्यर्थाभावात्यया सम्प्रति शब्द प्रादुर्भाव पश्चात् यथानुपूर्वयोग पद्य सादृश्य संपत्ति साकल्यान्त वचनेषु। अत्र प्रथमम् अत्रापि योग विभागः क्रियते। तर्हि अव्ययम् इति प्रथमो योगः, विभक्ति समीप इत्यादि द्वितीयो योगः। तर्हि अव्ययम् इति प्रथम योगे समर्थ इति आगच्छत्येव। तर्हि अर्थो भवति अव्ययं समर्थेन सह समस्यते सोऽव्ययी भावः। तर्हि अत्र दिशयोर्मध्ये अवदिशम्। अत्र दिस ओस अप इत्यस्मिन् विग्रहे अव्ययं वर्तते अप इति समर्थसुबन्तं दिस ओस इति तेन सह समस्यते। तर्हि अत्र समासः भवति। अथ च अग्रे किं भवति, भवान् वदतु अग्रे प्रक्रिया। अग्रे तस्मात् अग्रे सूत्रं प्रथमानिष्टं समासपरिणाम इति सूत्रं प्रवर्तते। अस्य वृत्तिवर्ते समासशास्त्रे प्रथमान्तम् अर्थः समासशास्त्रे प्रथमान्तम् उपसर्जन संज्ञं स्यात्। अर्थात् समास विधायक शास्त्रे प्रथमान्तम् यत् पदं तद्बोध्यं लक्ष्यस्थं यत् पदं तस्य उपसर्जन संज्ञा भवति। तस्मात् अत्र किं दिशा ओस अपित्यत्र समास विधायक शास्त्रं वर्तते अव्ययं विभक्ति समेत समृद्धि वृद्ध्यर्थाभावात्या संप्रत शब्द प्रादुर्भाव पश्चात् स्थान पूर्व योगपत्य सादृश्य संपत्ति साकल्यान्त वचनेषु इति समास विधायक शास्त्रम्। तत्र समास विधायक शास्त्रे प्रथमान्तं यत् पदं तर्हि अव्ययम् इति प्रथमान्तं पदं तद्बोध्यं लक्ष्यस्थं यत् पदं तर्हि अत्र अप् इति अव्ययम् इति प्रथमान्त विधायक शास्त्रेण इति समास विधायक शास्त्रे यत् प्रथमान्तम् अव्ययम् इति पदं तद् तेन बोध्यं वर्तते लक्ष्यस्थं पदम् अत्र अप् इति। तस्य किं भवति, उपसर्जन संज्ञा भवति। एवं च अग्रे का प्रक्रिया इति भवान् वदतु। अग्रे सूत्रं वर्तते उपसर्जनं पूर्वम्। अस्य वृत्तिः वर्तते समासे उपसर्जनं प्राक् प्रयोज्यम्। अर्थात् वृत्तौ समासे उपसर्जनस्य पूर्व प्रयोग यस्य उपसर्जन संज्ञा भवति तस्य पूर्व प्रयोगो भवति। तर्हि अत्र उप इत्यस्य उपसर्जन संज्ञा भवति, तर्हि तस्य पूर्व प्रयोगो भवति। तर्हि अत्र अपदिश इति भवति। अथ च अग्रे अत्र अम इत्यादि अपदिशम् इत्यादि सिद्ध्यति। अग्रे कः सूत्रः भवति। अग्रे अत्र सूत्रं प्रवर्तते नाव्ययी भावाद् पंचम इदं नास्ति। तत्र अग्रे सूत्रं वर्तते तत्र अग्रे सूत्रं प्रवर्तते अत्र अग्रे सूत्रं वर्तते एक विभक्ति च पूर्व निपाते आस्य वृत्ति वर्तते विग्रहे यत् नियत विभक्तिकं तदुपसर्जन संज्ञं स्यात् न तु तस्य पूर्व निपातः। अर्थात् विग्रहे यत् नियत विभक्तिकं भवति तस्य उपसर्जन संज्ञा भवति, किन्तु अनेन सूत्रेण यस्य उपसर्जन संज्ञा भवति तस्य पूर्व निपातः न भवति, अपितु
प्रथमानुर्दिष्टं समास उपसर्जनम् इत्यनेन सूत्रेण यत् अनेन शास्त्रेण यत् उपसर्जन संज्ञा होती तस्यैव उपसर्जनं पूर्वम् इत्यनेन पूर्व प्रयोगः होति। तस्मात् अतएव अत्र वृत्तौ लिखितं वर्तते न तु तस्य पूर्वनिपातः। तस्मात् अत्र विग्रह्य नियत विभक्तिकं ते दिशयोर्मध्ये अपि समित्य अत्र अस्य उदाहरणमिदं नास्ति। अस्य उदाहरणं निष्क्रान्तः कौसाम् आम् तस्यापलं वर्तते गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्व इति। तर्हि निष्क्रान्तः कौसाम्ब्या निष्कौशाम्ब इत्यत्र निष्क्रान्तः कौसाम्ब्या इत्यत्र अत्र यत् कौसाम्बी तत् कौसाम्बी षष्ठ्यन्तं निष्क्रान्तः कौसाम्बी पञ्चम्यन्तं निरादेः क्रान्ताद्यर्थे पंचम्यन्तं वर्तते। तस्मात् अत्र निष्क्रान्तेन कौसाम्ब्या अत्र यदि विग्रह क्रियते निष्क्रान्तः कौसाम्ब्या इति विग्रह क्रियते तर्हि अत्र निष्क्रान्त इत्यस्य विभक्ति परिवर्तनं भवति किन्तु कौसाम्ब्या इत्यत्र पंचमी विभक्ति वर्तते तस्य परिवर्तनं न भवति। तस्मात् अत्र कौसाम्ब्या इति नियत विभक्तिकं वर्तते कौसाम्बी इति तस्य किं भवति उपसर्जन संज्ञा भवति। एवञ्च कौसाम्बी इति स्त्री प्रत्ययान्तं तस्मात् दीर्घं वर्तते तस्य गोस्त्रियोरुपसर्जनस्य इत्यनेन तो अग्रे सूत्रं वर्तते। गोस्त्रियोरुपसर्जनस्य सूत्रं वर्तते। अस्य वृत्ति वर्तते उपसर्जनं योगो शब्दः स्त्री प्रत्ययान्तं च तदन्तस्य प्रातिपदिके ह्रस्वः स्यात्। तर्हि अत्र उपसर्जनं स्त्री प्रत्ययान्तं शब्दं वर्तते निष्कौसाम्बी इति तस्य अन्त्यस्य लः इकारस्य ह्रस्वः भवति तर्हि निष्कौसाम्ब इति भवति। तर्हि निष्कौसाम् अथ च सुआगच्छत् तस्य ऋत् विसर्गे निष्कौसाम्बी अस्य प्रयोगः सिद्धिः भवति। अग्रे सूत्रं किं वर्तते वदतु। अग्रे सूत्रं वर्तते नाभ्ये भावाल्पं तु पंचमे अर्थः उपसर्जनं योगो शब्दः स्त्री प्रत्ययान्तं च तदन्तस्य प्रातिपदिकस्य ह्रस्वः स्यात्। तर्हि उपसर्जनं स्त्री अन्तः ह्रस्वः वर्तते अचः आगमस्य। तर्हि अत्र अचस्य अनेन अचः आगच्छति अन्तस्य अचः ह्रस्वः स्यात्। तर्हि अन्तस्य तर्हि अच वर्तते उपसर्जन स्त्री प्रत्यान्त शब्दः कौसाम्बी इति तस्य अन्त्य अचः बकार ईकारः तस्य दीर्घ ईकारः उपसर्जनं योगो शब्दः स्त्री प्रत्ययान्तं च तदन्तस्य प्रातिपदिकस्य अचः ह्रस्वः स्यात्। तर्हि अत्र कीदृशः अर्थः अत्र कीदृशस्य अर्थस्य प्रवृत्तिः भविष्यति तादृशः अर्थः वो शब्दस्य भविष्यति वा तर्हि वो अंशं त्यक्त्वा यस्य अर्थस्य अत्र प्रवृत्तिः भवति सा अर्थः वक्तव्यः। उपसर्जनं यत् स्त्री प्रत्यान्तं तदन्तस्य प्रातिपदिकस्य अचः ह्रस्वः स्यात्। उपसर्जनं यत् स्त्री प्रत्ययान्तं कौसाम्बी इति तदन्तस्य प्रातिपदिकस्य अच कौसाम्बी इत्यत्र इकारः तदन्तस्य प्रातिपदिकस्य अन्त्य अच। अरे संपूर्णं न वदतु किञ्चित् किञ्चित् भवान् वक्तुं शक्नोति सम्यक्तया न संघटनं। उपसर्जनं यत् स्त्री प्रत्यान्तं तदन्तस्य प्रातिपदिकस्य अचः ह्रस्वः स्यात् इति अस्य अर्थस्य अत्र कौसाम्बी इत्यत्र प्रवृत्तिः भवति। तत्र उपसर्जनं यत् स्त्री प्रत्यान्तं वर्तते अत्र कौसाम्बी इति स्त्री प्रत्यान्तं गीप् स्त्री प्रत्यान्तं वर्तते गीप् इति स्त्री प्रत्यान्तं गीष् इति स्त्री प्रत्यान्तं वर्तते गीष् इति स्त्री प्रत्यान्तं वर्तते कौशाम्बी इति भवान् वदति गीष् स्त्री प्रत्यान्तं कौशाम्बी इति स्त्री प्रत्यान्तं वर्तते। तर्हि अत्र उपसर्जनं स्त्री प्रत्यान्तं तदन्त प्रातिपदिकं वर्तते अत्र कौशाम्बी इति निष्कौसाम्बी इति
एकं वदतु किमस्ति निष्कौशाम्बी। कदाचित् वदति कौशाम्बी कदाचित् उपसर्जनम यत् स्त्री प्रत्यांतम कौशाम्बी इति तदन्त प्रातिपदिक निष्कौशाम्बी इति तस्य अचः वर्तते निष्कौशाम्बी तत्र अन्त्यत् ईकारः वर्तते तस्य ह्रस्वः भवति अनेन तस्मात् निष्कौशाम्बी इति सिद्ध्यति उपसर्जनं यत् स्त्री प्रत्यांतम इति प्रत्यान्तं किमस्ति कौशाम्बी इति तदन्तं यत् प्रातिपदिकं किमस्ति निष्कौशाम्बी तस्य अन्त्यतः कौशाम्बी इत्यत्र ईकारः तस्य रसः भवति एवं चिन्तनं करणीयः कः दोषः तथा सम्यक्तया न करोति हा अग्रे वदतु अग्रे अग्रे सूत्रं वर्तते नाभ्ययी भावादतो किमपि लिखितं नास्ति वस्तुविषयस्य अव्ययी भावस्य इत्यव्ययत्वम् अव्ययी भावस्य इत्यव्ययत्वम् अब्दिशम् इत्यस्य विषये निष्कौशाम्बी अत्र नास्ति निष्कौशाम्बी प्रयोगः का भवति निष्कौशाम्बी आम् आम् सु इत्यस्य लोपः न भवति किमर्थं लोपः न भवति अत्र ह्रस्वः वर्तते अतिचाल्क्यादिलोपः भवति दीर्घगीया इत्यस्मात् परं यत् सूतिः इति सम्बन्धी अप्रयुक्तः भवति किन्तु अत्र तु ह्रस्वः वर्तते अग्रे वदतु अग्रे वर्तते नाभ्ये भावात् त्वं तु पंचम्या वृद्धि वर्तते अदन्ताद् व्ये भावात् सुपोन लुक् तस्य तु पंचमीं विना अमादेशश्च स्यात् अर्थात् अदन्तात् अव्ये भावात् सुपः लुक् न स्यात् तस्य तु पंचमीं विभक्तिं विना अमादेशः स्यात् तर्हि अत्र यत् अपदिस्थितिः वर्तते स अदन्त अव्ययी भावः वर्तते यतो यत्र अव्ययी भावः समासः अपि वर्तते एवञ्च दिशयोर् मध्ये अपदिशम् अलौकिक विग्रहः दिशा ओस् अप् सम्पूर्णं वदतु चेत् दिशा ओस् अप् इति वर्तते तस्य अव्ययम् इति योग विभागेन समासः भवति एवञ्च समासे कृते सति योग विभागेन किमर्थं न भवति सम्पूर्ण अव्ययं विभक्ति सूत्रेण किमर्थं भवति तो यत्र न विभक्ति वर्तते विभक्ति अर्थादिषु अत्र न वर्तते कः न वर्तते अपदिश इति दिशयोर् मध्ये अपदिशम् इत्यत्र दिशा ओस् अप् इति दिशा इति इत्यर्थादिषु कः न वर्तते विभक्त्यर्थादिषु वर्तमानम् अव्ययम् अपि इति नास्ति अत्र किमस्ति कः अर्थः वर्तते अत्र केवलम् अव्ययम् इति वर्तते अपि अच्छा अपि तस्य अर्थः नास्ति कोऽपि अर्थः नास्ति आम् कः अर्थः मध्ये इति अत्र वक्तव्यः आम् तस्मात् अत्र समासः भवति अव्ययम् इति योग विभागेन एवञ्च समासे कृते सति पुनः अत्र प्रातिपदिकसंज्ञा भवति प्रातिपदिकत्वात् सुपो धातु प्रातिपदिकयोः इत्यनेन सुपो लुक् भवति ओस् इत्यस्य एवञ्च अत्र प्रथमानिर्दिष्टं समास उपसर्जनम् इत्यनेन अप् इत्यस्य उपसर्जन संज्ञा भवति एवञ्च उपसर्जनं पूर्वम् इत्यनेन अप् इत्यस्य प्राक् पूर्वप्रयोगः भवति तर्हि अप् दिशा इति भवति एवञ्च पुनः अत्र एक विभक्ति चापूर् निपाते इत्यनेन दिशा इत्यस्य उपसर्जन संज्ञा भवति एवञ्च अगोस्य तर्हि अपदिस् इति भवति पुनः अत्र अदन्तव्ये अब दिशा इति गोस्तुपसर्गः न आम् आम् अत्र तु अव्ययभावः वर्तते आम् तर्हि अव्ययभावस्य अनव्ययत्वं भवति नपुंसकत्वं भवति तर्हि ह्रस्वः आम् का वर्तते अत्र किं भवति दिशयोर् मध्ये मध्यात् किमपि दिशयो इति नियत विभक्तिकं वर्तते दिशा इति नियत विभक्तिकं वर्तते तस्मात् उपसर्जन संज्ञा वर्तते तर्हि अत्र अदन्त अव्ययभावः वर्तते अपदिस् इति अदन्तात् तस्य तर्हि यत् सु वर्तते तस्य अम् इति भवति तस्य लुक् न भवति अपि तु तस्य सु इत्यस्य तत्र यत् सु इति वर्तते अपदिस् सु इति वर्तते तर्हि यत् सुप् वर्तते तस्य सुप् वर्तते कि सु वर्तते सु इति सु अपि सुप् अस्ति आम् सुप्रत्याहारे आगच्छति
तस्मात् तस्य लुक् न भवति, अपि तु अत्र पञ्चमी विभक्ति नास्ति, अपि तु प्रथमा विभक्ति वर्तते, अतः तस्य अमादेशः भवति। एवञ्च अमिपूर्व इत्यनेन पूर्वे कृते सति अपदिशम् इति भवति। एवञ्च क्लीबाव्यन्तपदिशं दिशोर्मध्ये विधिक् स्त्रियाम् इति अमरकोशकारः वदति। अग्रे सूत्रं वर्तते तृतीया सप्तम्योर्बहुलम्। अस्य वृत्तिः वर्तते अदन्तादव्ययी भावः तृतीया सप्तम्योर्बहुलम् भावः स्यात्। अत्र नाव्ययी भावादत्वं तु पञ्चम्यानेन अत्र अनेन तृतीया सप्तम्योः अपि नित्यम् अम्भावं प्राप्तं तस्य विकल्पार्थम् इदं सूत्रम्। अस्य अर्थः वर्तते अदन्तादव्ययी भावात् परस्य तृतीया सप्तम्योः बहुलम् अम्भावः भवति। तर्हि अत्र अपदिशम् इत्यत्र तृतीयायाम् अपदिश एकवारम् अपदिशम् इति प्रयोगं भवति, पुनश्च अपदिशम् अपदिशे और पुनश्च इत्यादयः प्रयोगाः भवन्ति। अथ च अत्र बहुलग्रहणस्य किं फलम् इति चेदुच्यते सुमद्रम् उन्मत्तगम् अत्र बहुलग्रहणेन किं भवति, सुमद्रम् उन्मत्तगङ्गम् इत्यादौ सप्तम्याः नित्यम् अम्भावो भवति। यतोहि चतुर्धा बहुलकं बाहुलकं भवति, क्वचित् प्रवृत्तिः क्वचित् अप्रवृत्तिः क्वचित् विभाषा क्वचित् अन्यदेव। तर्हि अत्र नित्यमेव प्रवृत्तिः भवति बाहुलकात्। पुनश्च अत्र विभक्ति इत्यादेः अर्थस्य विभक्ति इत्यादीनाम् उदाहरणानि कथ्यन्ते। पुनः तत्र प्रथमस्तावत् विभक्ति इति वर्तते। विभक्तेः उदाहरणं वर्तते हरौ इत्यादि हरि। अत्र लौकिक विग्रहः वर्तते हरौ इति, अलौकिक विग्रहः वर्तते हरिगि अधि इति। तत्र अत्र अस्य विभक्ति इत्यादि अर्थः भवति विभक्ति अर्थादिषु वर्तमानम् अव्ययं सुबन्तेन सह समस्या अर्थात् विभक्ति समीप समृद्धि विध्यर्था भावात्यया संप्रति शब्द प्रादुर्भाव पश्चात यथा आनुपूर्व यौग पद्य सादृश्य संपत्ति साकल्य अंत इत्येतेषु अर्थेषु वर्तमानं यदव्ययं तस् वर्तमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते सोऽव्ययी भावः, सः नित्यं समस्यते सोऽव्ययी भावः। अत्र नित्य समासे किं भवति, अविग्रहो अस्वपद विग्रहो वा भवति। तर्हि हरौ इति लौकिक विग्रहः वर्तते। तर्हि अस्वपद विग्रहो भवति, अर्थात् अन्येन पदेन समासः अन्येन पदेन विग्रहो भवति। तर्हि अत्र अन्येन पदेन इति पदेन समासो विग्रहो भवति हरौ इति। अथ च अधिपदेन समासः भवति हरिगि अधि इति। तर्हि अत्र हरिगि अधि इति लौकिक विग्रह वाक्यं भवति। पुनश्च अत्र जिज्ञासा भवति अधि इति निपातं वर्तते, अथ च कर्मणि द्वितीय सूत्रस्य वृत्तौ युक्तं वर्तते क्वचित् निपातेनाभिधानं वृषवृक्षोऽपि संवर्धयः स्वयं चित्तम् असाम्प्रतं। तर्हि अत्र क्वचित् निपातेनापि विधानं भवति, तर्हि अत्रापि अभिधानं भवति। तर्हि अत्र अधिकरण अर्थः उक्तः, अथ च उक्ते सर्वत्र प्रथमा एव भवति, यतोहि उक्तं वर्तते उक्तो अर्थः अन्तर्भूतः प्रातिपदिकार्थः सम्पन्नः, तस्मात् प्रातिपदिकार्थे प्रथमा विभक्तिः स्यात्। तर्हि अत्र प्रथमा विभक्तिः एव स्यात्, कथं सप्तमी विभक्तिः भवति इत्यपि उक्तं वर्तते। अत्र निपातेनाभिहितेऽप्यधिकरणे वचन सामर्थ्यात् सप्तमे। तर्हि अत्र निपातेन अधि इति निपातेन अभि उक्तेपि अत्र वचन सामर्थ्य तथा अत्र अर्थात् अत्र समर्थेन सुबन्तेनैव समासः भवति। तर्हि समर्थं सुबन्तम् आवश्यकं वर्तते। अथ च तेन अत्र सुबन्ते अधिक तेन अत्र सुबन्त इति वचन सामर्थ्यात् अत्र सप्तमी भवति। तस्मात् अत्र हरिगि अधि इति लौकिक विग्रहवाक्ये समासे सति अत्र प्रथमान्त पदेन अव्ययम् इति पदेन अत्र अव्ययम् इति पदेन अव्ययम् समास विधायक शास्त्र प्रथमान्तं पदं वर्तते। अधि अव्ययम् इति तद्बोध्यं लक्ष्यस्थं पदं वर्तते। अत्र अधि इति तस्य पूर्वनिपातः भवति। तर्हि अधि हरि इति भवति, समासत्वात् अस्य प्रातिपदिक संज्ञा भवति, प्रातिपदिकत्वात् सुप्लुक् भवति। पुनश्च
यत् पूर्वं प्रातिपदिकसंज्ञा आसीत् तस्य तेन एकदेशकृतम् अनन्यवत् अनन्यायेन तत् प्रातिपदिकत्वम् अधिहरीत्य तत्र आगच्छति सु आगच्छति अथ च तस्य लुक् भवति समो नपुंसकातनेन तर्हि अधिहरीति प्रयोगो भवति। अग्रे वदतु। अग्रे वर्तते अव्ययीभावस्य अयं नपुंसकं स्यात्। वदतु। आम्। तस्मात् अग्रे वर्तते अव्ययीभावस्य अयं नपुंसकं स्यात् इति उक्तिः। अव्ययीभावस्य इदं सूत्रं वदति यत् अव्ययीभावस्य अव्ययीभावं नपुंसकं भवति इति अर्थः। तर्हि अत्र अधिगोपम् इति गोपायतीति गाः पातीति वा गोपाः तस्मिन् इत्यधिगोपम्। तर्हि गोप इति अधिगोपम् इति लौकिक विग्रह एवञ्च गोप गी अधि इति गोपा गी अधि इति अलौकिक विग्रह वर्तते। तेन अत्र किं भवति समासः भवति विभक्ति समीप समृद्धि इति योग विभागेन एवं अत्र समासात् प्रातिपदिकसंज्ञा प्रातिपदिकत्वात् उपसर्जन सुपोधात् प्रातिपदिकत्वेन विभक्ति लुक् तर्हि गोपा अधि इति भवति एवञ्च उपसर्जन संज्ञा भवति अधि इत्यस्य तस्य पूर्णनिपातः भवति अधि गोपा इति भवति एवञ्च अत्र किं भवति अव्ययीभाव समासः वर्तते तेन अस्य क्या अव्ययीभाव नपुंसकं भवति तस्मात् अत्र अधि गोपा इति नपुंसकः भवति नपुंसकत्वात् ह्रस्वो नपुंसके प्रातिपदिकस्य तेन ह्रस्वे कृते सति अधि गोप इति भवति पुनः सु आगच्छति तस्य नाव्ययीभावादतं तु पंचम्या इत्यनेन अम् कृते सति तस्य लुक् न भवति अपितु नाव्ययीभावादतं तु पंचम्या इत्यनेन अम् कृते सति अमि पूर्व इत्यनेन पूर्वरूपे कृते सति अधिगोपम् इति सिद्ध्यति। पुनः अत्र कृष्णस्य समीपम् उपकृष्णम् इति समीपार्थ समीप इति समीपार्थ अत्र पंक्ति वर्तते तस्यापि अर्थः वदतु। अत्र अधिगोपम् तस्य अग्रे वर्तते तस्य अन्यः विषयः वर्तते समय ग्रामं आराधनात् इत्यादौ तु नाव्ययीभावः अन्याराधनात् कृष्णस्य समीपम् उपकृष्णम् इति वर्तते। तर्हि कृष्णस्य समीपम् उपकृष्णम् तस्मात् समीपार्थे वर्तमानम् अव्ययं वर्तते अत्र उप इति यतोहि तत्र कृष्ण अम् उप इति वर्तते तर्हि अत्र किं भवति पुनः विभक्ति इत्यनेन समीपार्थे वर्तमानम् अव्ययं वर्तते उप इति तस्य पुनः तस्य कृष्ण समर्थन संबंधेन कृष्ण इत्यनेन साकं किं भवति समासः भवति अव्ययीभाव समासः भवति एवञ्च समासत्वात् प्रातिपदिकसंज्ञा प्रातिपदिकत्वात् सुपोधातु प्रातिपदिक इत्यनेन सुइत्यस्य लुक् एवञ्च उप इत्यस्य पूर्वप्रयोग उपसर्जन संज्ञा तस्य पूर्वप्रयोगः एवञ्च तर्हि उपकृष्ण इति भवति। पुनः अत्र सु आगच्छति तस्य नाव्ययीभावादतं तु पंचम्या इत्यनेन अम् कृते सति उपकृष्णम् इति भवति। तर्हि कृष्णस्य समीपम् उपकृष्णम्। पुनः अत्र उच्यते अत्र एका पङ्क्तिः वर्तते समयाग्रामं निक्षालङ्काम् आराधनात् इत्यत्र तु नाव्ययीभावः अभितः परितः अन्यातरात् इति द्वितीया पंचम्योर्विधान सामर्थ्यात् अर्थात् अत्र समयाग्रामं निक्षालङ्काम् एवञ्च आराधनात् इत्यत्रापि किं समासः अव्ययीभाव समासः कथं न भवति इति उच्यते। तर्हि अत्र वदति यत् अत्र यदि किं भवति अव्ययीभाव समासः भवति तस्मात् किम् अत्र यत् अभितः परितः समयानिक्षा हा प्रतियोगेऽपि इति वार्तिकेन द्वितीया विभक्ति भवति तस्सा व्यर्थः भवति यतोहि यत्र यदि समासः सुप्लुक् भवति तस्मात् द्वितीयायाः श्रवणमेव न भवति तस्मात् द्वितीया विभक्ति विधानं किं भवति व्यर्थं भवति। एवञ्च एवमेव आराधनात् इत्यत्रापि किम् अन्याराधितरत्यधिक शब्दान् चित्तपदात् जाहि युक्ते इत्यनेन किं भवति अत्र पंचमी विधान सामर्थ्यात् किं न भवति अव्ययीभाव समासः न भवति। अग्रे मद्राणां समृद्धिः सुमद्रम् इत्यत्र किं मतलब लौकिक विग्रह मद्राणां समृद्धि सुमद्रम अलौकिक विग्रह मद्र आम
सु इति। तर्हि पुनः अत्र किम् अत्र समृद्ध्यर्थे वर्तमानम् अव्ययं वर्तते सु इति तस्य मद्राम् इति समर्थेन सुबन्तेन साकं समासः भवति। समासत्वात् प्रातिपदिकसंज्ञा प्रातिपदिकत्वात् सुपोलुक् एवं च अत्र यत् सु अव्ययं वर्तते सु इति तस्य उपसर्जन संज्ञा पूर्व प्रयोगः। तर्हि सु मद्रा सुमद्र इति भवति। पुनः अत्र किं सु आगच्छति तस्य अम् कृते सति पूर्वतेन पूर्व कृते सति सुमद्रम् इति भवति मुद्रा यवनानां एवं च रिद्धेराधिक्यं समृद्धि अत्र तो अग्रे वर्तते अभिवाचकस्य सूत्रे रिद्धेराधिक्यं अत्रैव वर्तते रिद्धेराधिक्यं अत्र नास्ति तत्र वर्तते रिद्धेराधिक्यं समृद्धि अनुरूप आत्मभाव संपत्ति इति भेदः। अत्र वदतु यवनानां वृद्धिर्यवनम् यार क्या है चलिए तस्मात् वृद्धि इत्यस्य उदाहरणं वर्तते यवनानां वृद्धिर्दुर्यवनम्। अत्र वृद्ध्यर्थे वर्तमानम् वर्तते यवनां दुर् इति वर्तते तत्र वृद्ध्यर्थे वर्तमानम् वर्तते दुर् इति तस्य यवनाम् इत्यनेन साकं समासः भवति। समासत्वात् प्रातिपदिकसंज्ञा प्रातिपदिकत्वात् सुपोलुक् भवति एवं च उपसर्जन संज्ञा किं कस्य दुर् इत्यस्य एवं च पूर्व प्रयोगः। तर्हि दुर् यवन इति भवति एवं च सु आगच्छति तस्य अम् कृते सति दुर्यवनम् इति सिद्ध्यति। एवं च अग्रे उदाहरणं वर्तते किम् अग्रे उदाहरणं वर्तते मक्षिकाणां भावो निर्मक्षिकम्। तर्हि अत्र कथम् आगतम् अत्र इदं विगतार्धिर्वृद्धि हरिशब्दस्य प्रकाश इति हरि अर्थाभावस्य वर्तते। हरिशब्दस्य प्रकाश इति हरि मैं देखा मक्षिणां ते अत्र मक्षिकाणां भावो निर्मक्षिकम्। तर्हि अत्र अर्थाभाव अर्थे वर्तमानम् अव्ययं वर्तते। तर्हि मक्षिका आम् निर् इति वर्तते। तर्हि अर्थार्थे वर्तमानम् अव्ययं किं वर्तते निर् इति वर्तते तस्य एवं च तस्य मक्षिकाम् इत्यनेन साकं समासः समासत्वात् प्रातिपदिकत्वं प्रातिपदिकत्वात् सुपोधातु प्रातिपदिकत्वेन सुप् इति सुलुक् भवति एवं च उपसर्जन संज्ञा भवति निर् इत्यस्य तस्य पूर्व प्रयोगे कृते सति तर्हि निर्मक्षिका इति भवति। एवं च किं सु आगच्छति सु इत्यस्य एवं च नपुंसकं भवति ह्रस्वः भवति अव्ययभाषितेन नपुंसकं भवति एवं च ह्रस्वं भवति। ह्रस्वो नपुंसके प्रातिपदिकस्य तेन निर्मक्षिक इति भवति एवं च सु तस्य अम् कृते सति पूर्वरूपे कृते सति निर्मक्षिकम् इति सिद्ध्यति। पुनः अत्र अत्ते इत्यस्य हिमस्यात्ययो अतिहिमम् अत्ययो ध्वंसः। तर्हि अत्र अतिहिमम् इत्यत्र हिमस्य हिम गस् अति इति वर्तते। तर्हि अत्र अत्ते अर्थे वर्तमानम् अव्ययं वर्तते किम् अति इति एवं च समरसुबन्तं वर्तते हिम गस् इति तस्य समासः भवति। समासत्वात् सुपोधातु प्रातिपदिकत्वेन समासत्वात् प्रातिपदिकसंज्ञा प्रातिपदिकत्वात् सुपोधातु प्रातिपदिकत्वेन सुप् इति सुलुक् भवति। एवं च पूर्वोपकारे कृते सति अतिहिमम् इति सिद्ध्यति। एवं च सम्प्रति इत्यस्य अत्ययो ध्वंसः। तर्हि अत्ते इत्यस्य अर्थः वर्तते ध्वंस इति। एवं च निद्रा सम्प्रति न युज्यते इति अतिनिद्रम्। अत्र सम्प्रति अर्थे वर्तमानम् तर्हि अत्र निद्रा सम्प्रति न युज्यते इत्यत्र निद्रा सु अति निद्रा आम् अति इति वर्तते। एवं च अत्र समासः अस्ति। समासत्वात् प्रातिपदिकसंज्ञा प्रातिपदिकत्वात् सुप्लुक् एवं च पूर्वकार्ये कृते सति अतिनिद्रम्। तस्मात् प्रातिपदिकत्वात् सुपोलुक् भवति एवं च पूर्वकृते एवं च अव्यवभाषितेन नपुंसकसंज्ञा नपुंसकत्वात् ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन ह्रस्वे कृते सति अत्र एवं च सु तस्य अम् कृते सति अतिनिद्रम् इति सिद्ध्यति। पुनः अत्र अग्रे कस्य उदाहरणम् उक्तं भवति अत्र निद्रा सम्प्रत्यर्थे वर्तमानम् अव्ययं निद्रा सम्प्रति न युज्यते इति उक्तम्। अत्र अग्रे वर्तते निद्रा सम्प्रति न युज्यते शब्द प्रादुर्भाव। तर्हि हरिशब्दस्य प्रकाश इति हरि इति वर्तते। तर्हि अत्र हरिगस् इत्यस्मिन् अलौकिक विग्रहे समासे कृते सति इत्यस्य पूर्व प्रयोगे समासत्वात् प्रातिपदिकस्य संज्ञा तस्य शुभलुके अत्र पुनश्च एकदेशुकितम् अनन्यवत् अनन्यायेन प्रातिपदिकसंज्ञायां सु आगच्छति तस्य लुक् तस्य अम् भवति तस्य लुकि इति हरि इति प्रयोगो भवति।
अथ च पश्चात् ते विष्णोः पश्चात् अनुविष्णु अत्र विष्णुगस अनु विष्णुः पश्चात् इति लौकिक विग्रहो वर्तते विष्णुगस अनु इति अलौकिक विग्रहे अत्र विष्णुगस अनु अनु इति अलौकिक विग्रहे समासे सति समासः प्रातिपदिक संज्ञा तस्य लोके विष्णु अनु इति विष्णु अनु इति भवति अथ च अनु इत्यस्य पूर्व प्रयोगो भवति तर्हि अनु विष्णु इति भवति अथ च सु आगच्छति तस्य लोके सु आगच्छति तस्य लोके अनु विष्णु इति भवति अथ च अग्रे अनु विष्णु पश्चात् यथा यथार्थः चत्वारि यथार्थः वर्तते योग्यता विप्सा पदार्थान् अद्वैत इति चत्वारि यथार्थः वर्तन्ते तर्हि योग्यता रूपस्य योग्यम् अनुरूपम् अत्र रूपगस अनु इत्यस्मिन् अलौकिक विग्रहे समासे सति समासत्वात् प्रातिपदिक संज्ञा प्रातिपदिकता पंक्ति वर्तते पश्चात् शब्दस्य तु नायं समासः तत्र पश्चात् शब्दोऽपि अव्ययं वर्तते तेतस्य योगे समासो भवति न भवति अस्मिन् विषये पंक्ति वर्तते पश्चात् शब्दस्य तु नायं समासः अर्थात् सूत्रे यत् पश्चात् शब्दं वर्तते तस्य अभिप्रायः पश्चात् शब्देन समासः स्यात् इति नास्ति अपि तु पश्चात् व्यर्थक तत्र अनुशब्देन समासो भवति यतो हि भाष्यकारेणापि उक्तं वर्तते आकरे यत् ततः पश्चात् संसते ध्वंसते इति भाष्यप्रयोगं कृतम् अतएव तेषामेव अनुकरणेन वयमपि तत्र पश्चात् शब्देन समासो न क्रियते अपि तु अनु इति पश्चाद्यर्थकेन अव्ययेन सह एव समासः क्रियते तर्हि अग्रे यथार्थाः चत्वारि यथार्थानि वर्तन्ते योग्यता विसा पदार्थाः न द्रव्यते सादृश्यानि योग्यता योग्यस्य उदाहरणं वर्तते अनुरूपम् अस्य अलौकिक विग्रहो वर्तते रूपस्य योग्यम् अलौकिक विग्रहो वर्तते रूपगस अनु अस्मिन् विग्रहे समासे सति समासत्वात् प्रातिपदिक संज्ञा शुभलोके पुनश्च अनु इत्यस्य पूर्व प्रयोगे अनुरूप इति भवति एकदेशं कृतं न्यायेन प्रातिपदिक संज्ञा भवति सु आगच्छति तस्य लोके तस्यां भवति तर्हि अनुरूपम् इति प्रयोगो भवति विप्सा इत्यस्य उदाहरणं वर्तते अर्थं प्रति प्रत्यर्थं तर्हि अत्र अर्थं प्रति प्रत्यर्थम् अत्र अर्थ अं प्रति इत्यस्मिन् अलौकिक विग्रहे समासे सति अर्थ अं प्रति इत्यस्मिन् अलौकिक विग्रहे समासे सति समासतः प्रातिपदिक पुनः पूर्ववत् कृते सति अनुरूप प्रत्यर्थमिति भवति अथ च प्रतिशब्दस्य विप्सायां कर्म लक्ष्यत्वम् इत्यादिना कर्मप्रयोजने संज्ञा भवति तेन कर्मप्रयोजने संज्ञा विधान सामर्थ्यात् प्रतिशब्दयोगे द्वितीयागर्भं वाक्यं भवति यतो हि अव्ययविभक्ति समासः नित्य वर्तते तर्हि नित्य प्रत्यर्थमिति प्रयोगः स्यात् किन्तु तत्र प्रतिशब्दस्य विप्सायां कर्मप्रवचनीय संज्ञा विधानं वर्तते लक्ष्यत्वम् इत्यादिना अतः तेन अत्र तद्योगे अर्थात् प्रतिशब्दयोगे द्वितीयागर्भं वाक्यं भवति तेन अर्थं प्रति इति इत्यं प्रयोगो दृश्यते प्रत्यर्थम् इत्यं प्रयोगो दृश्यते अथ च अत्र अग्रे पदार्थान् वृत्तेः उदाहरणं वर्तते यथाशक्ति अस्य शक्तिम् अनतिक्रम्य यथाशक्ति इति लौकिक विग्रहः वर्तते और अथ च शक्तिषु यथा इत्यस्मिन् अलौकिक विग्रहे समासो भवति तर्हि शक्ति यथा इति भवति यथा इत्यस्य पूर्वप्रयोगे यथाशक्ति इति भवति सु आगच्छति तस्य लोके क्रियते सति यथाशक्ति इति प्रयोगो भवति सादृश्य इत्यस्य उदाहरणं वर्तते हरे सादृश्यं सहरि अत्र हरिगस सह इत्यस्मिन् अलौकिक विग्रहे समासे सति हरि समासत्वात् प्रातिपदिक संज्ञा प्रातिपदिकत्वात् शुभलोके हरि सह इति भवति अथ च अव्ययी भावे चाकाले अथ च अत्र साहित्यस्य पूर्वप्रयोगे सह हरि इति भवति अव्ययी भावे चाकाले अनेन साहित्यस्य स भावो भवति तर्हि सहरि इति भवति अथ च अग्रे अग्रे उदाहरणं वर्तते अग्रे आन्पूर्वे इति वर्तते तस्य उदाहरणं वर्तते ज्येष्ठस्यान्पूर्वे इत्यं ज्येष्ठम् अत्र ज्येष्ठगस
आन पूर्व ज्येष्ठ गस अनु इत्यस्मिन् अलौकिक विग्रहे समासे समासः भवति समासः प्रातिपदिक संज्ञा प्रातिपदिकत्वा शुभलोके अत्र ज्येष्ठ अनु इति भवति अनु इत्यस्य पूर्वप्रयोगे अनुज्येष्ठ इति भवति सुवागच्छति तस्य अम् कृते अनुज्येष्ठम् इति प्रयोगो भवति। पुनश्च अग्रे वर्तते चक्रेड युगपत् अतः युगपत् इत्यस्य उदाहरणं वर्तते चक्रेड युगपत् इति सचक्रं भवति अत्र सूत्रं प्रवर्तते अव्ययीभावे च काले वृत्तौ अपि उक्तं वर्तते चक्रेड युगपत् इति विग्रहे अग्रे सूत्रम् उक्तमेव दीक्षित महोदयेपि अव्ययीभावे च काले यस्य अर्थः वर्तते सहस्य स भावो स्यात् अव्ययीभावे न तु काले अर्थात् काल भिन्नार्थ प्रतिपादक सह शब्दस्य स भावो स्यात् अव्ययीभाव समासे तर्हि अत्र काल भिन्नार्थ वाचकम् वर्तते तो साहित्य अत्र साहित्यस्य युगपत् इति अर्थो वर्तते अतः कालवाचकः नास्ति तेन अत्र समासो भवति अत्र समासे अत्र सभावो भवति तस्य पूर्वप्रयोगे सति सचक्रम् इति प्रयोगो भवति अस्य च काले अर्थे यत्र भवति तत्र सः पूर्वार्धम् इत्यादौ तत्र सभावो न भवति यतोहि तत्र पूर्वार्धवाचकं वर्तते सः पूर्वार्धं तत्र पूर्वार्धेन सह इति कालवाचकः वर्तते तस्मात् तत्र सभावो न भवति। पुनश्च सादृश्यम् आगतं तस्य उदाहरणं वर्तते सदृशः सख्या ससखी सदृशः सख्या ससखी तत्रापि सखिता सह इत्यस्मिन् अलौकिक विग्रहे सखिता सह इत्यस्मिन् अलौकिक विग्रहे समासे सति तत्र समासत्वात् प्रातिसंज्ञा शुभलोके सभावे अव्ययीभावे च काले सभावो भवति तर्हि ससखी इति प्रयोगो भवति। पुनश्च अत्र जिज्ञासा भवति यथार्थे सादृश्यम् आगतं तर्हि अत्र पुनः सूत्रे सादृश्य ग्रहणं किमर्थं तत्र वृत्तौ एव दीक्षित महोदयैः उक्तं वर्तते यथार्थत्वेनैव सिद्धे सादृश्य ग्रहणं गुणभूतेऽपि सादृश्ये यथा स्यात् इत्येवम् अर्थम् अर्थात् यत्र सदृशः गौडः भवति सदृश शब्दः गौडः सदृशार्थकः अव्ययः गौडः वर्तते भवति तत्रापि तस्यापि समासो स्यात् इत्येवम् अर्थम् अत्र सदृश शब्दः वर्तते यतो हि अत्र गौड मुख्य कार्यं सम्प्रत्यायति न्याय अत्र मुख्य यद् यथार्थे सदृशः आगच्छति तेन यत्र प्रधानी भूतः सदृशः भवति सहरि इत्यादौ तत्रैव यतोहि तत्र हरे सादृश्यम् इति भवति तत्र सादृश्यः प्रधानी भूतः वर्तते अतः तस्य तु भवति किन्तु यत्र सदृशार्थकः अव्ययः गौडः भवति सदृशार्थकम् अव्ययं गौडः भवति यथा ससखी इत्यादौ तत्र किं भवति तत्र समासो न भविष्यति तस्मात् तत्रापि समासः यथा स्यात् तदर्थं सूत्रे सादृश्य ग्रहणं वर्तते तर्हि अत्र समासे सति सदृशः सख्या ससखी इति सिद्ध्यति। अच्छा अग्रे उदाहरण संपत्ति अग्रे आगतं संपत्ति इति संपत्ति से इत्यस्य उदाहरणं वर्तते छत्राणां संपत्तिः सच्छत्रम् अत्र छत्राणां संपत्तिः इति वर्तते छत्र आम सः इति वर्तते छत्र आम सम इति वर्तते अथ च छत्र आम सः इति वर्तते तस्य साहित्यस्य भावस्य सच्छत्रम् इति भवति प्रातिसंज्ञा इत्यादि पूर्ववत् भवति तत् पूर्वप्रयोगे सति सच्छत्रम् इति भवति अत्र संपत्ति समृद्धेयोः कः भेदः इति चेत् वृत्तौ एव उक्तं रिद्धेराधिक्यं समृद्धि अर्थात् यत्र रिद्धेः आधिक्यं भवति तत् समृद्धिः भवति अथ च अनुरूप संपत्तिः अनुरूप आत्मभावे वर्तते अतः उभयोः भेदः वर्तते उभयोः भिन्नं वर्तते अथ च अग्रे वर्तते साकल्य इति साकल्यस्य उदाहरणं वर्तते अत्र संपत्ति साकल्य इत्यस्य उदाहरणं वर्तते त्रिणम् अप्यपरित्यज्य सत्रिणम् अस्ति अर्थात् भोजने त्रिणमपि न त्यजति अर्थात् संपूर्णं खादति लेश मात्रमपि न त्यजति अत्र त्रिणभक्षणे तात्पर्यं नास्ति अपि तु साकल्येन अत्र संपूर्ण भोजने तात्पर्यं वर्तते अर्थात् स्थाल्यां यत् भोजनं वर्तते तत् सर्वं खादति
तृण मात्रमपि न त्यजति, लेश मात्रम् अल्पं किञ्चिदपि न त्यजति, सर्वं खादति। अथ च अग्रे अन्ते अन्ते इत्यस्य उदाहरणं वर्तते अग्निग्रन्थपर्यन्तम् अधीते। तर्हि अत्र साग्नि अग्नि अग्नि अग्निषु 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 सः इति वर्तते। तत्रापि साहित्य समासे सति समासत्वात् प्रातिसंख्या सुब्लोके साहित्य पूर्वप्रयोगे स्वभावे च स अग्नि इति भवति, दीर्घे साग्नि इति रूपं भवति। सर्वेभ्यो नमो नमः।